इदानीं वयं सूर्यसिद्धान्तस्य तृतीयाध्यायोक्तप्रकारेण किञ्चित् दिक्साधनार्थं प्रयत्नं कुर्मः। तत्र तृतीयः अध्यायः भवति त्रिप्रश्नाधिकारः इति। तत्र त्रिप्रश्नो नाम कः इति पृष्टे सति दिक् देश कालज्ञानं यथा भवेत् तज्ज्ञानमेव तत्र त्रिप्रश्नः। तत्र आरम्भे उक्तं दिक् इति। निर्धारणं कथम् इति तत्र जिज्ञासा। तदर्थं ग्रन्थकारः शिलातलेम्बुसंशुद्धे वज्रलेपे पिवासमे इत्यादिना श्लोकचतुष्टयम् उक्तवान् अस्ति। इदानीं यथामति किञ्चित् सुलभतया अवगमनं यथा भवेत् तथा विवरणं कर्तुम् इच्छामि। एवं तदेव दिक्साधनम् अस्माकं विद्यापीठे ये छात्राः पठन्ति तैः निर्धारितं वर्तते। तदेव तत्र किञ्चित् प्रदर्शयामः। तत्र आरम्भे उक्तमस्ति शिलातलेम्बुसंशुद्धे वज्रलेपे पिवासमे तत्र शङ्क्वङ्गुलैरिष्टैः समं मण्डलमालिखेत् इति। अर्थात् अस्य श्लोकस्य तात्पर्यम् एवं भवति, किञ्चित् समीचीनभूतलस्य निर्माणं कर्तव्यम् इति। अत्र वीडियो मध्ये भवन्तः द्रष्टुं शक्नुवन्ति, वृत्तद्वयं लिखितमस्ति। तत्र बहिस्थवृत्तं किं सूचयति इत्युक्ते तन्मध्ये विद्यमानभूतलं वज्रलेपे पिवासमे इत्याद्युक्तप्रकारेण तत्र अत्यन्तसुष्ठुरूपेण सिद्धं कृतमस्ति, सिद्धमस्ति इति तत्र विचारः। तन्मध्ये स्थापयेत् शङ्कुं कल्पनात् द्वादशाङ्गुलम् इति अग्रिमश्लोकपङ्क्तिः। वृत्तमध्ये एकः शङ्कुः स्थापनीयः, तत् तादृशः शङ्कुः भवेत्, शङ्कुः एव वृत्तस्य त्रिज्या भवेत् इति विचारः। वृत्तस्य त्रिज्या भवेत्, किन्तु शङ्कोः परिमाणं एवमेव भवेत् इति स्पष्टतया नोक्तं। कल्पनात् द्वादशाङ्गुलं, द्वादशाङ्गुलशङ्कु गणितदृष्ट्या उपयोगी भवति इत्यतः शास्त्रेषु द्वादशाङ्गुलशङ्कोः ग्रहणं क्रियते, न तु अन्यविधपरिमाणं। 37 अङ्गुलात्मकशङ्कु अपि गृह्यते कदाचित्। प्रसिद्धरूपेण द्वादशाङ्गुलशङ्कोः ग्रहणं क्रियते। इदानीम् अस्माभिः द्वादशाङ्गुलशङ्कुः इति न स्वीकृतं, किन्तु कश्चन शङ्कुः स्वीकृता वर्तते। तादृशशङ्कु यद्वर्तते तदेव त्रिज्यां प्रकल्प्य तत्र वृत्तचिह्नं कुर्वन्तः सन्ति छात्राः। एवं वृत्तं कृत्वा तत्र वृत्तपरिभ्रमणमपि कुर्वन्तः सन्ति। तादृशवृत्तनिर्माणार्थं रज्जु स्वीकृत्य तत्र चिह्नं कृत्वा भूमौ तत्र किमपि तथा ज्ञानं भवेत् तादृशं रेखाङ्कनं तत्र कृतवन्तः छात्राः। एवं यदा वृत्तं निर्मीयन्ते अस्माभिः तत्र छायामापनं कर्तव्यं भवति। तत्र अग्रिमश्लोकपङ्क्तिः तच्छायाग्रं स्पृशेद्यत्र वृत्ते पूर्वापरार्धयोः इति उक्तमस्ति। नाम छाया तत्र बहिरपि भवति। सूर्योदयः यदा भवति तदा छाया अत्यन्तदीर्घरूपा भवति। सा छाया अन्तः आगत्य यदा वृत्तपरिधिं स्पृशति, शङ्कुच्छाया यदा वृत्तपरिधिं स्पृशति तत्र चिह्नं कार्यं। पूर्वस्यां दिशि अपि चिह्नं कार्यम्, अपरस्यां दिशि अर्थात् पश्चिमस्यां दिशि अपि चिह्नं कार्यं भवति। तत्रैव एतादृशचिह्नकरणावसरे तत्र भवन्तः अहोरात्रवृत्तस्यापि कल्पनां कर्तुं शक्नुवन्ति। एवम् इदानीं तत्र छात्रः चिह्नं
कुर्वन् अस्ति तद् भवन्तः पश्यन्तः सन्ति। इदानीं काचित् जिज्ञासा उदेति। का जिज्ञासा? सूर्यः पूर्वे उदेति, पश्चिमे अस्तमेति। सूर्यः यस्यां दिशि उदेति सा पूर्वादिक्, यस्यां दिशि अस्तमेति सा पश्चिमादिक् इति ज्ञायते खलु। अत्र दिङ्निर्धारणार्थम् एतादृशपरिश्रमः किमर्थम् इति प्रथमजिज्ञासा भवति। तत्र एवमस्ति, पूर्वादिक् पश्चिमादिक् इति यद् दिङ्निर्देशः अस्माभिः क्रियते तत्र स्थूलसूक्ष्मभेदेन द्विधा भवति। पूर्वस्यां दिशि अयमस्ति इति यदुच्यते अथवा अमुकदेशः पूर्वस्यां दिशि वर्तते इति यद्वदामः सादिक् स्थूलादिक्। किन्तु यागशालनिर्माणकार्येऽपि वा गृहनिर्माणकार्येऽपि वा सूक्ष्मदिक् अपेक्षितं भवति। अथवा गृहे कश्चित् प्रकोष्ठनिर्माणावसरेऽपि वा सूक्ष्मदिक् अस्माकं कृते अपेक्षितं भवति। तत् सूक्ष्मदिक् निर्धारणं कथम् इति अस्माभिः प्रथमतया ज्ञातव्यं। यत्र सूर्यः उदेति यत्र अस्तमेति तत् पूर्वस्यां दिक् पश्चिमस्यां दिक् इति पश्चिमादिक् इत्यादिकम् अस्माभिः यदुच्यते सा स्थूलादिक्। यतोहि सूर्यः यथा पूर्वस्यां दिशि गच्छति तथैव दक्षिणोत्तरमपि गच्छति। तदर्थमेव अस्माभिः उत्तरायणं दक्षिणायनम् इत्यादि अस्माभिः उच्यते। अयनं नाम गमनं। सूर्यः उत्तरं गच्छति उत्तरायणे, दक्षिणायने दक्षिणा दिक् गच्छति। तस्मात् एषा पूर्वा इति साक्षात् अस्माभिः वक्तुं न शक्यते सूर्यं दृष्ट्वा। तर्हि कथं कार्यम् इति चेत् तत्र सूर्य एवं छायानिरीक्षणं तत्र कर्तव्यं। वृत्तं विलिख्य वृत्तपरिधिं सूर्यः यत्र स्पृशति अर्थात् शङ्कुच्छाया वृत्तपरिधिं यत्र स्पृशति पूर्वस्यां दिशि अर्थात् प्रथमतया रविः पूर्वस्यां दिशि उदेति इत्यतः सा छाया दक्षिणस्यां दिशि पतति। एवमेव यत्र सूर्यास्तः भवति तत्र पूर्वस्यां दिशि छाया पतति। एतत् मनसि स्थापनीयं। सूर्यस्य विरुद्ध दिक् भवति छायायाः। तस्मात् छाया यत्र प्रथमतया वृत्तपरिधिं स्पृशति सा दिक् पश्चिमादिक् भवति। यत्र छाया अनन्तरं वृत्तपरिधिं स्पृशति सा दिक् भवति पूर्वादिक्। एवं छायानिरीक्षणं यत्र अस्माभिः क्रियते तदा स्थूला पूर्वा पश्चिमादिक् लभ्यते। इदानीं छायाग्रे चिह्नं कृत्वा अपरस्यां दिशि तत्र वृत्तं झटिति स्पृशति शङ्कोः छाया। यदा एवं प्रतिवारं चिह्नं कुर्मः तदा सूर्यस्य अहोरात्रवृत्तमपि अस्माभिः ज्ञातुं शक्यते। वस्तुतः एवं अस्माभिः निरीक्षणादिकं यदि क्रियते तदा सरलरेखा इव काचित् रेखा उत्पद्यते। इव पदं किमर्थं? सर्वदा तत्र सूर्यगमनं सरलरेखा इव न भवति। तस्मात् सरलरेखा इव एका रेखा उत्पद्यते। अस्माकं कृते इदानीम् अत्यन्तम् अनिवार्यं वृत्तपरिधौ छाया यत्र स्पृशति तावदेव। अन्यत् सर्वम् उत्तरायणं दक्षिणायनम् इत्यादि ज्ञानार्थम् एवमेव अहोरात्रवृत्तकल्पनार्थं क्रान्तिवृत्तकल्पनार्थम् इत्यादि ज्ञानार्थमेव तत्र अपेक्षितम्। इदानीं भवान् तत्र पश्यन् अस्ति वृत्तपरिधिं द्वितीयवारं छाया स्पृशति। तत्र कश्चित् छात्रः इदानीं चिह्नमपि करोति। तत्र अपरा चिह्नं करोति। इदानीं
पूर्वादिक् लभ्यते अस्माकं कृते इति ज्ञायते। इदानीं तत्र छात्रः पूर्वस्यां दिशि अपि चिह्नं कृतवान्। इदानीमेव मया उक्तं पूर्वस्यां दिशि सूर्यः उदेति चेदपि प्रथमतया सः पश्चिमस्यां दिशि छायाम् उत्पादयति। पश्चिमस्यां दिशि अस्तमेति सूर्यः अर्थात् पूर्वस्यां दिशि छायां ददाति इति विचारः। एवं पूर्वापर स्थूलपूर्वापरदिक् निर्णयः जातः। अग्रे श्लोकपङ्क्तिः एवमस्ति। तत्र बिन्दु विधायोभौ वृत्ते पूर्वापराभिधौ तन्मध्ये तिमिनारेखा कर्तव्या दक्षिणोत्तरा इति वदति। स्थूलादिक् प्राप्तमस्ति, सूक्ष्मदिक् ज्ञानं कथं भवति इत्युक्ते किञ्चित् मया एव निर्मितमस्ति, तद् भवान् पश्यति। तत्र रेखागणितीयसिद्धान्तमनुसृत्य अस्माभिः तत्र कार्यं कर्तव्यं भवति। इदानीं वृत्तमेकं निर्मितं, मध्ये केन्द्रमस्ति, भवान् जानाति। पुनः मृत्वर्णरूप काचित् रेखा तत्र ज्यारूपा लिखिता वर्तते। तत्र एषा रेखा अस्माभिः छायया स्वीकृता पूर्वापररेखा इति भवता ज्ञातव्यम्। एवं रेखां स्वीकृत्य तस्यार्धं कर्तव्यम् अथवा तस्यार्धं कर्तव्यं। तत्र अर्धं कृत्वा तत्र लम्बरूपा काचित् रेखा निर्मेय। तत् कथं कर्तव्यं, कथं कर्तुं शक्यते इति पृष्टे सति तत्र रेखा यावदस्ति तस्याः रेखायाः अर्धापेक्षया अधिक मानयुक्तत्रिज्यां स्वीकृत्य, त्रिज्या नाम मापनं, तादृशं स्वीकृत्य तत्र मत्स्यनिर्माणं कर्तव्यम्। इदानीं मत्स्यनिर्माणमपि अहं कुर्वन् अस्मि। तत् मत्स्यनिर्माणं जातम्, एकस्यां दिशि जातम्, अपरस्यां दिशि अपि कर्तव्यम्। एवं मत्स्यनिर्माणं यत्र भवति तत्र मुखपुच्छ इति तत्र व्यवहारः। तत् मुखपुच्छ रूप बिन्दु यत्र भवति तयोः मेलनरूप काचित् रेखा, सरलरेखा निर्माणं कर्तव्यं भवति। यथा अस्माभिः रेखा क्रियते सा रेखा पूर्वस्थापितछाया रेखा या वर्तते तस्याः लम्बरूपा जाता। एवं या लम्बरूपा रेखा अस्ति सा साक्षात् उत्तरदक्षिणरेखा जाता। एवं उत्तरदक्षिणरेखा या वर्तते तस्याः अर्धं कुर्मः, तत्रापि लम्बरूपा रेखा एका निर्मेया भवति। सा रेखा सूक्ष्मा पूर्वापररेखा भवति इति शास्त्रज्ञानं। तदर्थमेव तन्मध्ये तिमिनारेखा कर्तव्या दक्षिणोत्तरा, याम्योत्तरदिशोर्मध्ये तिमिना पूर्वपश्चिमा इति ग्रन्थकारः वदति। नाम इदानीं पूर्वापररेखा या लब्धा, अर्थात् छायया या पूर्वापररेखा लब्धा, तस्याः अर्धरूपा लम्बरूपा च याम्योत्तररेखा भवति। एषा याम्योत्तरदिङ्निर्धारणं करोति, सूक्ष्मयाम्योत्तरदिङ्निर्धारणं करोति। तस्याः अर्धरूपा या रेखा लम्बरूपा पूर्वोक्तरूपेण मत्स्यं संसाद्य अर्धापेक्षया अधिकं त्रिज्यां स्वीकृत्य तत्र मत्स्योत्पादनं कर्तव्यम्। एवं मत्स्यं स्वीकृत्य तन्मत्स्ययोगरूप या रेखा भवति सा केन्द्रं भित्त्वा गच्छति। तदा सापि उत्तरदक्षिणरूपा रेखा भवति। एवं कृते सति तत्र उत्तरदक्षिण पूर्वपश्चिम दिक् निर्धारणं सम्यक् भवति। इदानीम् अत्र क्षेत्रेपि यथा निर्मितं तद् भवन्तः द्रष्टुं शक्नुवन्ति। तत्र क्षेत्रे सम्यक् मत्स्यनिर्माणमपि कृतं वर्तते। इदानीं भवान् सम्यक् ज्ञातवान् इति अहं चिन्तयामि।
यदि भवान् न जानाति, नावगतवान्, पुनरेकवारं पश्यतु, अवश्यम् अवगच्छति। अत्रैव उपदिक् निर्धारणमपि भवता कर्तुं शक्यते। तत् कथम् इत्युक्ते इदानीम् उत्तरपश्चिमदक्षिणपूर्वदिक् निर्धारणं कृतमस्ति। उत्तरपूर्वयोर्मध्ये उत्तरदिक् मध्यबिन्दुं पुनः पूर्वदिक् मध्यबिन्दुं स्वीकृत्य एका रेखा कार्या। तस्याः रेखायाः अर्धं यदि क्रियते सा रेखा भवति तत्र उपदिक् निर्धारणरूपा रेखा भवति। एवमेव पूर्वदक्षिणदिक् पुनः दक्षिणपश्चिमादिक् पुनः पश्चिम उत्तरादिक् स्वीकृत्यापि एवमेव भवान् स्वयं कर्तुं शक्नोति। उत्तरदिशोर्मध्ये तिमिना पूर्वपश्चिम दिङ्मध्यमत्स्यैः संसाध्य विदिशः तद्वदेव हि इति सूर्यसिद्धान्तोक्तप्रकारेण दिङ्निर्धारणं जातं भवति। एवं भवान् एकवारं सम्यक् अवलोकयतु। अत्र कश्चन सन्देहः यदि भवति तर्हि भवान् स्वयं प्रष्टुं शक्नोति। समूहमाध्यमेन पृच्छतु, सर्वेषाम् उपकाराय भवति। धन्यवादः।